इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदांगो वेदवित् कविः सर्वगः सर्ववित् भानुः विश्वक्सेनः जनार्दनः वेदः वेदवित् अव्यङ्गः वेदांगः वेदवित् कविः इत्येवं नामानि वर्तन्ते। तत्रादौ सर्वगः इति नाम सर्वं गच्छति इति सर्वगः इति विग्रहो वक्तव्यः। सर्वं गच्छति इत्युक्ते व्याप्नोति इत्यर्थः। सर्वव्यापी इत्यर्थो भवति। सर्वगः इति शब्दस्य तृधातोः वनि प्रत्यये सर्वम् इति शब्दो भवति। एवं गमधातोः डप् प्रत्यये सर्वगः सर्वगाय नमः इति चतुर्थ्यन्तं प्रयोक्तव्यं। ततः परं सर्ववित् सर्वशब्दस्तु पूर्वमेव उक्तः। सर्ववित् इत्यत्र विदुधातुः विदृल्लाभे इति प्राप्त्यर्थकः। विदुधातुः विदृल्लाभे इति धातुः। तस्मात् विप्रत्ययः सर्ववित् सर्वं वेत्ति इति सर्ववित् अथवा सर्वं विन्दति इति सर्ववित् द्वेधा। विदुधातुः द्वेधा वर्तते। ज्ञानार्थकः अपि अस्ति प्राप्त्यर्थकः अपि अस्ति। उभयथापि दोषो नास्ति। एवञ्च सर्वं वेत्ति अथवा सर्वं विन्दति इति सर्ववित् सर्ववित् सर्वविदौ सर्वविदः इत्येवं दकारान्त शब्दो लभ्यते। क्विबन्त शब्दः सर्वविदे नमः इति चतुर्थ्यां प्रयोक्तव्यं। भानुः इति ततः परं नाम। सर्वगः सर्वविद् भानुः भाति इति भानुः भाति इति भानुः इति वक्तव्यं। भादीप्तौ इति धातोः नु प्रत्ययः भानुः इति शब्दो लभ्यते। तत्र तमेव भान्तम् अनुभाति सर्वं तस्य भासा सर्वमिदं विभाति इति उपनिषद्वाक्यम् अस्ति। तदनुसारेण सर्वस्यापि भासकः स्वयं च सर्वदा भासमानः स्वप्रकाश आत्मस्वरूपः इत्यर्थे भानुः इति शब्दः प्रयोक्तुं शक्यते। यद्यपि अयं शब्दः आदित्यः इत्यर्थे रूढो वर्तते। आदित्यस्य यः स्वभावः सः परमात्मनि स्वीक्रियते इति कृत्वा आदित्यस्यापि सर्वस्यापि भासकं चैतन्यम् इत्यभिप्रायेण भानुः इति पदं भगवतः नामधेयत्वेन अत्र स्वीक्रियते। उकारान्तशब्दः भानुः भानु भानवः इति भानवे नमः इति प्रयोक्तव्यं। ततः परं विश्वक्सेनः इति तत्र विश्वक्सेनः इत्यत्र विषुधातुः विषुधातुः न विषु इति अव्ययं सर्वव्यापकः इत्यर्थे विषु इत्यव्ययं। विषु इति शब्दात् तत्र अंचु गतिपूजनयोः इति कश्चन धातुरस्ति। तत्र क्विन् प्रत्ययः योजनीयः। तर्हि विषूची इति अंचु धातुं योजयित्वा अंचति इति विश्वक् विषु अंचति इति विषूची विषु अंचति इति विषूची इति विग्रहः। पिन् प्रत्ययान्त शब्दः अनन्तरं स्त्री प्रत्ययः अपेक्षते। विषूची इति शब्दः लभ्यते। ततः परं तेना शब्दः निष्पादनीयः। शीञ् बन्धने इति धातोः सेना शब्दः निष्पादनीयः न प्रत्ययं कृत्वा। शीञ् बन्धने इति धातोः न प्रत्यये सेना इति लभ्यते। बध्नाति इति रिपुं बध्नाति इति सेना इति शब्दस्य अर्थः। रिपुं बध्नाति शत्रुं बध्नाति इति सेना। एवञ्च विषूची इत्यत्र यः क्विन् प्रत्ययः तस्य उत्वं कृत्वा विश्वक् सेना यस्य सः विश्वक् सेनः इति शब्दः निष्पादयितुं शक्यते। विश्वक् सेना यस्मात् इति वा कश्चित् समासः वक्तव्यः। यस्य वशात् यस्मात् कारणात् सर्वा सेना सर्वत्र व्याप्ता इति किमपि अर्थं स्वीकृत्य योजयितुं शक्यते। सेना इत्यस्य लोकरक्षण उपायः
इति लक्ष्यार्थः स्वीकर्तव्यः। तर्हि भगवतः सेना सर्वत्र व्याप्ता इत्युक्ते किमुक्तं भवति? लोकरक्षणाय उपायाः भगवता सर्वत्र प्रसारिताः वर्तन्ते इति कृत्वा तादृशः अयं भगवान् इति अभिप्रायेण विश्वक्सेनः इति शब्दः कर्तव्यः। अनन्तरं जनार्दनः इति, जनार्दनः जायन्ते इति जनाः, जनिधातोः अच् प्रत्ययः, जनान् अर्दयति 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 इत्यस्य हिनस्ति नाशयति पीडयति इति जनार्दनः। अर्धहिंसायाम् इति धातुः, अर्धहिंसायाम् इति धातोः अथवा अर्धगतौ इति धातोः ल्युप् प्रत्ययः, ल्युः, तत्र अनादेशे अर्दनः इति भवति। अर्दनः अर्दयति इति अर्दनः, जनान् अर्दयति, तत्र दुर्जनान् इति स्वीकर्तव्यम्, यतः सज्जनानां द्रोहो न कर्तव्यः, अतः दुर्जनान् पीडयति हिनस्ति इत्यर्थे जनार्दनः इति शब्दः लभ्यते। जनार्दनाय नमः। अथवा अर्धधातुः याचनम् इत्यर्थेपि अर्धधातुः वर्तते। तर्हि जनैः अर्ध्यते इति जनार्दनः, जनैः याच्यते प्रार्थ्यते अयं भगवान् जनैः अर्ध्यते इति जनार्दनः इत्यपि शब्दः कर्तुं शक्यते। तत्र कर्मणि ल्युट् प्रत्ययः स्वीकर्तव्यः, अर्दनः इति शब्दस्तु लभ्यते। तथा च किञ्चित् अर्थभेदः भवति, अर्थद्वयेपि इदं नाम स्वीकर्तुं शक्यते। अनन्तरं वेदः, वेदो वेदविदव्यङ्गो इत्यत्र वेदशब्दः, वेदः वेद इति प्रसिद्धं पदं, वेदयति इति वेदः इति वेदधातोः अच् प्रत्ययः कर्तव्यः। वेदयति ज्ञापयति बोधयति इति वेदशब्दस्य अर्थो लभ्यते। भक्तानां कृते भगवान् आत्मस्वरूपं बोधयति, स्वकीयं स्वरूपं बोधयति इति कृत्वा भगवानेव वेदः इति स्तूयते। वेदशब्दस्य यद्यपि मुख्यार्थः अन्यः वर्तते, तथापि भगवतः स्तुत्यर्थं भगवानेव वेदः इत्येवम् उपचारेण वा इदं नाम अत्र प्रयुक्तमस्ति। वेदाय नमः इति चतुर्थ्यन्तं प्रयोक्तव्यं। ततः परं वेदवित् इति शब्दः, वेदं वेत्ति इति वेदवित्, वेदं वेत्ति अथवा वेदार्थं वेत्ति, विदन्ति धर्मः, धर्ममिति वेदः, अनेन येन धर्मः ज्ञायते सः वेदः। करणार्थे घञ् प्रत्ययः। एवञ्च वेदं वा वेदार्थं वा वेत्ति इति वेदवित्, क्विबन्तशब्दः, वेदवित् इति क्विबन्तशब्दः, वेदविदे नमः इति चतुर्थ्यन्तं प्रयोक्तव्यम्। अनन्तरम् अव्यङ्गः, अव्यङ्गः तत्र अव्यक्तः इति शब्दस्य अर्थः। अव्यङ्गो नाम अव्यक्तः, अव्यक्तोऽयम् अचिन्त्योऽयम् इत्यादि श्रुतौ परमात्मा अव्यक्त इति उक्तं। बाह्यैः करणैः अवगन्तुं न शक्यते, सूक्ष्मरूपत्वात् इति अव्यक्तः भगवान् इति वक्तुं शक्यते। अव्यक्त इत्यर्थे अव्यङ्गशब्दः। अव्यङ्गः इति कथम् इति चेत् अङ्गति, अङ्गति नाम गच्छति इत्यर्थः। अगिगतौ इति गत्यर्थधातुः, अगिगतौ इति धातोः घनि प्रत्ययः, अधिकरणार्थे घनि प्रत्ययः, एवम् अधिकरणार्थे वा अन्यस्मिन् अर्थे वा तेन घनि प्रत्यये कृते अङ्गः इति शब्दो लभ्यते। विगतम् अङ्गं यस्य सः व्यङ्गः, विगतम् अङ्गं यस्य, विगतानि अङ्गानि यस्य, अङ्गानि इत्युक्ते ज्ञानकरणानि इत्यर्थः। यस्य ज्ञानकरणानि न सन्ति सः व्यङ्गः, व्यङ्गः। ज्ञानकरणानि न सन्ति इत्युक्ते प्रसिद्धैः ज्ञानकरणैः अवगन्तुम् अशक्यः इत्यर्थे व्यङ्गः इति शब्दो भवति। अथवा न तस्य कार्यं करणं च विद्यते इत्यादि श्रुत्यनुसारं करणशून्यः, करणशून्यः इति भगवतः एव विशेषणं दीयते। भगवान् तथा न करणशून्यः इति अन्यः स्वीकर्तव्यः, तस्य विपरीतम् अर्थम् आदाय भगवान् स्तोतव्यः। भगवान्स्तु अव्यङ्गः, अव्यङ्गः इत्युक्ते अन्ततो गत्वा ज्ञानादिना परिपूर्णः इत्यर्थः। यस्य तु ज्ञानकरणानि नापेक्ष्यन्ते अथवा ज्ञानकरणानि विनापि ज्ञानं यस्य परिपूर्णं वर्तते, स्वप्रकाशम् आत्मस्वरूपम् इति कृत्वा भगवान् अव्यङ्गः इति उच्यते। सर्वज्ञः इति अन्ततो गत्वा अव्यङ्गशब्दस्य अनया रीत्या उच्यमाने अर्थो भवति। इतः परं प्रकारान्तरेणापि वक्तुं शक्यते। तदानीम् अव्यङ्गः इति शब्दस्य प्रारम्भे उक्तरीत्या अव्यक्तः इत्यर्थः लभ्यते।
सोऽपि अन्यः प्रकारः तत्र किं कर्तव्यम् अञ्जु धातुः स्वीकर्तव्यः अञ्जु धातुः व्यक्तीकरणम् इत्यर्थे स्पष्टीकरणम् इत्यर्थे अञ्जु धातुः स्वीकर्तव्यः ततः घञ् प्रत्ययः तर्हि व्यक्तिः इत्यस्य विशिष्टा वि उपसर्गपूर्वकं वि उपसर्गं योजयित्वा विशिष्टम् इत्यर्थे वि उपसर्गस्य योजने विशिष्टा अभिव्यक्तिः इत्यर्थे व्यक्तिः इति शब्दो भवति विशिष्टः प्रकाशः विशिष्टं स्फुरणम् इत्यर्थे वि उपसर्गं योजयित्वा व्यक्तिः इति शब्दो भवति व्यङ्गः इत्यपि शब्दो भवति व्यक्तिः इत्यर्थे एव व्यङ्गः इति शब्दो भवति पूर्वं वि इति उपसर्गः विपरीतार्थे विगतम् इत्यर्थे वि इति उपसर्गः योजितः इदानीं विशिष्टम् इत्यर्थे वि इति उपसर्गः योज्यते एवञ्च व्यङ्गो नाम सम्यक् प्रकाशमानः इत्यर्थो भवति तस्य विपरीतं न व्यङ्गः अव्यङ्गः इति यदा उच्यते तदा अव्यक्तः इत्यर्थो भवति अव्यङ्गाय नमः इति चतुर्थ्यन्तं प्रयोक्तव्यम् अनन्तरं वेदाङ्गः इत्यस्ति तत्रापि अङ्गधातोः घञ् प्रत्यये अङ्गम् इति अङ्गधातोः अङ्ग इत्येव धातुरस्ति घञन्तशब्दः यदा स्वीक्रियते तर्हि अङ्गम् इति लभ्यते सर्वैः वेदैः वेदं प्रति अङ्गभूताः वेदाङ्गाः भवन्ति अथवा वेदरूपाणि अङ्गानि यस्य वर्तन्ते सः वेदाङ्गः वेदाङ्गाय नमः इति कर्तुं शक्यते स्वस्य स्वरूपज्ञानाय वेद एव अङ्गं भगवतः इत्येवं वेदाङ्गः वेदः अङ्गं यस्य सः वेदाङ्गः इति कर्तव्यं सुलभतया शब्दः लभ्यते वेदाङ्गाय नमः ततः परं वेदाङ्गो वेदवित् कविः इति नामद्वयम् अवशिष्टं वर्तते वेदवित् इति पूर्वमेव सुबन्तशब्दः उक्तः वेदं वेत्ति इति वेदवित् वेदविदे नमः वेदान् वेदं वेत्ति इति पूर्वमेव अर्थः उक्तः इति कृत्वा पौनरुक्तिं वारयितुं वेदान् विचारयति इत्यर्थो वक्तव्यः अथवा एकत्र वेदं वेत्ति इति अथवा वेदार्थं वेत्ति इति अथवा वेदार्थं विचारयति इति अथवा वेदं प्राप्नोति इति विधधातोः अन्यस्मिन् अर्थे प्रयोगो वर्तते तम् अर्थं स्वीकृत्य अर्थभेदं सम्पाद्य पुनरुक्तिः वारणीया पुनरुक्तिदोषो वारणीयः एकस्मिन्नेव श्लोके वेदवित् इति यदा द्विवारम् आगच्छति तर्हि अर्थभेदं स्वीकृत्य नामभेदः स्वीकर्तव्यः वेदविदे नमः इति अनन्तरं कविरिति कविः क्रान्तदर्शी इत्यर्थे कविः इति शब्दः प्रयुज्यते सर्वदृक् इत्यर्थः अर्थे पर्यवसानं भवति यतोहि क्रान्तदर्शी नाम क्रान्तं नाम किं यत् अतीतं तदेव क्रान्तम् अतीतं जानाति इत्यनेन अतीतम् अनागतं सर्वं जानाति इत्यर्थः विवक्षा लभ्यते तथा च कविः कविशब्दस्तु कथं निष्पादनीयः कु शब्दे इति धातोः इप्रत्ययः कु शब्दे इति धातु शब्दार्थकः कु धातोः इप्रत्ययः कविः इति लभ्यते कविशब्दस्तु रूढः पण्डितः इत्यर्थे सर्वदर्शी इत्यर्थे दीर्घदर्शी इत्यर्थे सर्वज्ञः बुद्धिमान् इत्याद्यर्थेषु कविशब्दः रूढो वर्तते कविर्मनीषी इत्यादि ईशावास्यमन्त्रे कविर्मनीषी परिभूः स्वयंभूः एवं ईशावास्य उपनिषन्मन्त्रे कविशब्दप्रयुक्तः प्रसिद्धः अयं शब्दः इकारान्तशब्दः कवये नमः इति चतुर्थ्यन्तं प्रयोक्तव्यम्